Spine straight. Close your eyes. Take a deep breath in and exhale. Take a deep breath in. Exhale. Take a deep breath in. Hold it there. Hold. Hold. ॐ श्री गणेशाय नमः। ॐ श्री सरस्वत्यै नमः। ॐ श्री गुरुभ्यो नमः। समस्तजनकल्याणे निरतं करुणामयं नमामि चिन्मयं देवं सद्गुरुं ब्रह्मविद्वरं सद्गुरुं ब्रह्मविद्वरं यो अन्तः प्रविश्य मम वाचमिमां प्रसुप्ताम् सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम् प्राणान्नमो भगवते पुरुषाय तुभ्यम् श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् राम नाम वरानने आपदामपहर्तारम् दातारम् सर्वसम्पदाम् लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकिकोकिलम् मनोजवं मारुततुल्यवेगम् जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनम् Pranams to the Lord. Pranams to all the Mahatmas in tonight's Srimad Valmiki Ramayana session. We are still in our first Kandavari. We have finished 52 and we are inching slowly and gradually towards completing this kanda. Let's do maximum whatever we can in today's session, starting from 53rd sarga. Volunteers, please raise hands. Laritama. So in this three Panchasha Sarga, what are we going to see? Heartily entertained along with his army by Vasishtha, with delicious foods and drinks yielded by his cow of plenty. Vishwamitra asked of him the cow, which Vasishtha, what was that? Which Vasishtha declines to part with. Did we hear somebody speak now? Yeah. They joined the meeting. Someone joined the meeting now. Joined with the audio on, I think, yeah. And they Okay. switched off. Okay, so then maybe I should to mute upon entry when this problem is solved. So let us start. एवमुक्ता वसिष्ठेन एवमुक्ता वसिष्ठेन सबला शत्रुसूदन शबला शत्रुसूदन विदधे कामधुक् कामान् विदधे कामधुक् कामान् यस्य यस्येप्सितं यथा यस्येप्सितं यथा इक्षून्मधूंस्तथा लाजान् इक्षून्मधुस्तथा लाजान् मैरेयांश्च वरासवान् मैरेयांशवरासवान् मानानि च महार्हाणि
पानानि च महार्हाणि भक्ष्यांश्चोच्चावचानपि भक्ष्यांशोच्चावचानपि एवमुक्तावसिष्ठेन शबला शत्रुसूदन विदधे कामधुक् कामान् यस्येप्सितं यथा इक्षोन्मधुस्तथा लाजान् मैरेयांश्च वरासवान् पानानि च महार्हाणि भक्ष्यांश्चोच्छावचानपि cha and not cha. Thus instructed by Vasishtha, O destroyer of foes, Shabala, a cow of plenty as she was, yielded all luxuries as desired by each particular individual of Vishwamitra's camp. Sugar canes, including all the products, sugar, etc., honeys of various kinds, so even fried grains of paddy, maireya, a kind of wine made of jaggery and other substances, and excellent spirituous liquors distilled from boiled or unboiled sap of sugar cane, as well as other costly drinks and foods of various kinds, especially those requiring mastication also. Wow. So they had a party, asking for all Maireya and Asavas. Asavas are those fermented drinks. एवमुक्तावसिष्ठेन शबला शत्रुसूदन विदधे कामधुक् कामान् यस्य यस्येप्सितं यथा इक्षुन्मधुंस्तथा लाजान् मैरेयं शरासवान् पानानि च महार्हाणि भक्ष्यांश्चोच्चावचानपि उष्णाढ्यस्योन्दनस्यात्र उष्णाढ्यस्योदनस्यात्र राशयः पर्वतोपमाः राशयः पर्वतोपमाः पृष्टान्यन्नानि सूपांश्च पृष्टान्यन्नापि सूपांश्च नान्यन्नानि अन्नानि न मृष्टान्यन्नानि सूपांश्च दधिकुल्यास्तथैव च दधिकुल्यास्तथैव च We'll do one more. उष्णाढ्यस्योदनस्य नानास्वादुरसानां च नानास्व नानास्व स्वादुरा सारी नानास्वादुरसानां च खाण्डवानां तथैव च खाण्डवानां तथैव च भोजनानि सुपूर्णानि भोजनानि सुपूर्णानि गौडानि च सहस्रशः गौडानि च सहस्रशः उष्णाढ्यस्य उदनस्यात्र राशयः पर्वतोपमाः पृष्टान्यन्नानि सूपांश्च दधिकुल्या तथैव च नानास्वादुरसानां च खाण्डवानां तथैव च भोजनानि सुपूर्णानि गौडानि च सहस्रशः In this feast could be seen heaps as high as mountains of steaming rice, varieties of sweet rice boiled in milk, that means like payasam, Prabhat. Nay, pulses boiled into liquid form with salt and condiments, and so even so streams of curds as also milk and ghee, and also silver plates in thousands brimful with delicious fruit juices of various kinds as well as sweetmeats. Oh, real party is going on. उष्णाढ्यस्य उदनस्यात्र राशयः पर्वतोपमाः मृष्टान्यन्नानि सूपांश्च दधिकुल्यास्तथैव च नानास्वादुरसानां च खाण्डवानां तथैव च भोजनानि सुपूर्णानि गौडानि च सहस्रशः सर्वमासीत् सुसन्तुष्टम् सर्वमासीत् सुसन्तुष्टम्
हृष्टपुष्टजनायुतम् हृष्टपुष्टजनायुतम् विश्वामित्रबलं राम विश्वामित्रबलं राम वसिष्ठेन सुतर्पितम् वसिष्ठेन सुतर्पितम् हम्म। सर्वमासीत् सुसन्तुष्टम् हृष्टपुष्टजनायुतम् विश्वामित्रबलं राम वसिष्ठेन सुतर्पितम् Fully entertained by Vasishtha. O Rama, the entire army of Vishwamitra, wholly composed as it was of joyous and well-fed men, felt highly gratified. Sarvamasit sutam santushtam hrishtapushta janayitam Vishwamitra balam Rama Vasishtena sutarpitam Vishwamitro hi rajarshihi विश्वामित्रो हि राजर्षिः हृष्टपुष्टस्तदाभवत् हृष्टपुष्टस्तदाभवत् शान्तः पुरवरो राजा शान्तः पुरवरो राजा सब्राह्मणपुरोहितः सब्राह्मणपुरोहितः सामात्यो मन्त्रिसहितः सामात्यो मन्त्रिसहितः सभृत्यः पूजितस्तदा सभृत्यः पूजितस्तदा युक्तः परमहर्षेण युक्तः परमहर्षेण वसिष्ठमिदमब्रवीत् वसिष्ठमिदमब्रवीत् विश्वामित्रो हि राजर्षिः हृष्टपुष्टस्तदाभवत् शान्तः पुरवरो राजा सब्राह्मणपुरोहितः सामात्यो मन्त्रिसहितः सभृत्यः पूजितस्तदा युक्तः परमहर्षेण वसिष्ठमिदमब्रवीत्. Detained on that occasion along with the foremost inmates of his gynecium as well as with the Brahmanas that had accompanied him, including his family priests, and even so with his ministers and counselors and dependents too. King Vishwamitra, a veritable sage among kings, felt rejoiced and strong, full of supreme delight. He spoke to Vasishtha as follows. विश्वामित्रो हि राजर्षिः हृष्टपुष्टस्तदाभवत् शान्तः पुरवरो राजा सब्राह्मणपुरोहितः सामात्यो मन्त्रिसहितः सभृत्यः पूजितस्तदा युक्तः परमहर्षेण वसिष्ठमिदमब्रवीत् पूजितोऽहं त्वया ब्रह्मन्. पूजितोऽहं त्वया ब्रह्मन्. What happened? Say again. पूजितोऽहं त्वया ब्रह्मन्. ब्रह्मन् न not ण पूजार्हेण सुसत्कृतः पूजार्हेण सुसत्कृतः श्रूयतामभिधास्यामि श्रूयतामभिधास्यामि वाक्यं वाक्यविशारद वाक्यं वाक्यविशारद पूजितोऽहं त्वया ब्रह्मन् पूजार्हेण सुसत्कृतः श्रूयतामभिधास्यामि वाक्यं वाक्यविशारद. honored and sumptuously entertained by you, who are deserving of honor yourself, O Holy One. I shall now prefer a request to you, O Master of Expression. Pray, listen. पूजितोऽहं त्वया ब्रह्मन् पूजार्हेण सुसत्कृतः श्रूयतामभिधास्यामि वाक्यं वाक्यविशारद गवांशतसहस्रेण गवांश गवांशतसहस्रेण दीयतां शबला मम दीयतां शबला मम रत्नौ हि भगवन्नेतत् रत्नौ हि भगवन्नेतत् रत्नहारी च पार्थिवः रत्नहारी च पार्थिवः गवांशतसहस्रेण
दीयतां शबला मम रत्नौ हि भगवन्नेतत् रत्नहारी च पार्थिवः Shabala may kindly be handed over to me in exchange for 100,000 cows, as she is a jewel, and a king is the proper person who ought to receive a jewel. Gavanshata दीयतां शबला मम रत्नं हि भगवन्नेतत् रत्नहारी च पार्थिवः. Next three verses. तस्या तस्मान् मे शबलान् देहि तस्मात् मे शबलान् देहि ममैषा धर्मतो द्विज ममैषा धर्मतो द्विज एवमुक्तस्तु भगवान् एवमुक्तस्तु भगवान् वसिष्ठो मुनिपुङ्गवः वसिष्ठो मुनिपुङ्गवः विश्वामित्रेण धर्मात्मा विश्वामित्रेण धर्मात्मा प्रत्युवाच महीपतिम् प्रत्युवाच महीपतिम् नाहं शतसहस्रेण नाहंशतसहस्रेण नापि कोटिशतैर्गवा नापि कोटिशतैर्गवाम् राजन् दास्यामि शबलाम् राजन् दास्यामि शबलाम् राशिभिरजतस्य वा राशिभिरजतस्य वा न प्र अह, न परित्यागमर्हेयम् न परित्यागमर्हेयम् मत्सकाशादरिन्दम मत्सकाशादरिन्दम तस्मान्मे शबलान् देहि ममैषा धर्मतो द्विज एवमुक्तस्तु भगवान् वसिष्ठो मुनिपुङ्गवः विश्वामित्रेण धर्मात्मा प्रत्युवाच महीपतिम् नाहंशतसहस्रेण नापि कोटिशतैर्गवाम् राजन् दास्यामि शबलाम् राशिभिरचदस्य वा न परित्यागमर्हेयम् मत्सकाशादरिन्दम परित्यागम अर्हेयम मत्सकाशात अरिंदम. Thank you, Lalita Ma. Therefore, make over Shabala to me. She is rightfully mine, O holy Brahmana. Thus addressed by Vishwamitra, the almighty Vasishtha, the foremost among ascetics, whose mind was given to piety, replied to the king as follows. I shall never part with Shabala, even in exchange for 1,000,000,000 cows, much less for 100,000. Nay, not even for heaps of silver coins. She does not deserve to be weaned from my presence, O subduer of foes. Arindama. Tasma, subduer of foes. Arindama. Tasman me shabalan dehi mamaisha dharmato dvija eva muktastu bhagavan vasishtho muni pungavaha विश्वामित्रेण धर्मात्मा प्रत्युवाच महीपतिम् नाहं शतसहस्रेण नापि कोटिशतैर्गवा राजन् दास्यामि शबलाम् राशिभिरजतस्य वा न परित्यागमर्हेयम् मत्सकाशादरिन्दम. सजीव जी. 3 verses. शाश्वती शबला मह्यम् शाश्वती शबला मह्यम् कीर्तिरात्मवतो यथा कीर्तिरात्मवतो यथा अस्यां हव्यं च कव्यं च अस्यां हव्यं च कव्यं च प्राणयात्रा तथैव च प्राणयात्रा तथैव च स्वाहाकारवषट्कारौ आयत्तम sorry आय- आयत्तमग्निहोत्रं च आयत्तमग्निहोत्रं च बलिर्होमस्तथैव च बलिर्होमस्तथैव च
स्वाहाकारवषट्कारौ स्वाहाकारवषट्कारौ विद्याश्च विविधास्तथा विद्याश्च विविधास्तथा आयत्तमत्र राजर्षे आयत्तमत्र राजर्षे Shakespeare will come over. No. सर्वमेतन्न संशयः सर्वमेतन्न संशयः सर्वस्वमेतत् सत्येन सर्वस्वमेतत् सत्येन मम तुष्टिकरी तथा मम तुष्टिकरी तथा शाश्वती शबला मह्यं कीर्तिरात्मवतो यथा अस्यां हव्यं च कव्यं च प्राणयात्रा तथैव च आयतमग्निहोत्रं च बलिर्होमस्तथैव च स्वाहाकारवषट्कारौ विद्याश्च विविधास्तथा आयतमत्र राजर्षे सर्वमेतन्न संशयः सर्वस्वमेतत्सत्येन मम तुष्टिकरी तथा Sabala is inalienable from me, even as glory is inalienable from a man practicing Raja Yoga, the methods of mind control. Moreover, an offering made to the gods in sacrifices and that to the mains in the course of a Shraddha, as well as the sustenance of my life, depends on her. Nay, Agnihotra, daily oblations to the sacred fire, as well as Bali, the offering of a portion of the daily meal to all creatures, also known as Bhuta Yajna, which consists in throwing up into the air near the house door morsels of food before taking one's meal. And even so, Vaishwadeva, an offering made to all deities by presenting oblations to the kitchen fire before meals, sacrifices characterized by repetition of the declinable Swaha and Vashat at the end of the name of the deity to whom an offering is made, and even so, the uttering of the various mantras in as much as capacity to utter them, rooted as it is in the satisfaction of hunger and bodily strength, etc., is derived from the milk of this cow. All this, no doubt, rests on this cow alone. O royal sage, she is my all, as also the source of my delight through her sight, etc. I say on oath. See, that means indirectly what we have been told that how much yajnas we have to do. While eating, we have to offer. So all this we'll have to note. It is not to say Vishwamitra doesn't know what is Vasishtha's routine or this. It has been expressed, that means these routines are followed by a householder, by one who is a rishi is telling to him means telling to us. That's how this conversation we have to understand. Are we offering? Are we doing Shraddha Karmas? Are we offering our daily food? What are we doing? We'll have to think of. Are we doing Tarpanam? शाश्वती शबला मह्यं कीर्तिरात्मवतो यथा अस्यां हव्यं च कव्यं च प्राणयात्रा तथैव च आयत्तमग्निहोत्रं च बलिर्होमस्तथैव च स्वाहाकारवषट्कारौ विद्याश्च विविधास्तथा आयत्तमत्र राजर्षे सर्वमेतन्न संशयः सर्वस्वमेतत्सत्येन मम तुष्टिकरी तथा. All five together. कारणैर्बहुभिराजन् कारणैर्बहुभिराजन् न दास्ये शबलान् तव न दास्ये शबलान् तव वसिष्ठेनैव मुक्तस्तु वसिष्ठेनैव मुक्तस्तु विश्वामित्रो ब्रवीत् तदा विश्वामित्रो ब्रवीत् तदा सौरब्धतरमत्यर्थम् सौरब्धमत सौरब्धमतरम not ma सौरब्धमततरमत्यर्थम् saurabdha not ma saurabdha tara सौरब्धतरमत्यर्थम् correct
वाक्यं वाक्यविशारदः वाक्यं वाक्यविशारदः हैरण्यकक्षग्रैवेयान् हैरण्यकक्षग्रैवेयान् सुवर्णाङ्कुशभूषितान् सुवर्णाङ्कुशभूषितान् ददामि कुञ्जराणान्ते ददामि कुञ्जराणां ते सहस्राणि चतुर्दश सहस्राणि चतुर्दश हैरण्यानां रथानां च हैरण्यानां रथानां च श्वेताश्वानां चतुर्युजाम् श्वेताश्वानां चतुर्युजां ददामि ते शतान्यष्टौ ददामि ते शतान्यष्टौ किङ्किणीकविभूषितान् किङ्किणीकविभूषितान् अयानां देशजातानां हयानां देशजातानां कुलजानामहौजसा कुलजानां महौजसां सहस्रमेकं दश च सहस्रमेकन्दश च ददामि तव सुव्रत ददामि तव सुव्रत नानावर्णविभक्तानां नानावर्णविभक्तानां वयस्थानां तथैव च वयस्थानां तथैव च ददाम्येकां गवां कोटिम् ददाम्येकां कोटिं सबलादीयतां मम शबलादीयतां मम हम्म, कारणैर्बहुभिराजन् न दास्ये शबलान् तव वसिष्ठैनैव मुक्तस्तु विश्वामित्रो ब्रवीत्तदा संरब्धतरमत्यर्थं वाक्यं वाक्यविशारदः हैरण्यकक्षग्रैवेयान् सुवर्णाङ्कुशभूषितान् ददामि कुञ्जराणां ते सहस्राणि चतुर्दश हैरण्यानां रथानां च श्वेताश्वानां चतुर्युजां ददामि ते ददामि ते ददामि ते शतान्यष्टौ किङ्किणीकविभूषितान् हयानां देशजातानां कुलजानां महौजसां सहस्रमेकन्दश च ददामि तव सुव्रत ददामि तव निषट् ददामि तव सुव्रत नानावर्णविभक्तानां वयस्थानां तथैव च ददाम्येकां कोटिं शबलादीयतां मम ददाम्येकां गवां कोटिं शबलादीयतां मम. For these numerous reasons, I shall not give Shabala to you. Thus addressed by Vasishtha, Vishwamitra, who was an expert in making out the meaning of words, then made the following reply in really most importunate tone. I offer to you 14,000 elephants, equipped with girths and chains of gold and decked with gourds, also of gold. I further offer to you 800 gold chariots, driven by 4 white horses each, and decorated with small tinkling bells. I shall also give you a sage of noble vows, 11,000 highly spirited horses of excellent breed and born in territories noted for their horses. Over and above these, I shall give you 1 crore of young cows, distinguished by their different colors. Only let Shabala be given in exchange for these. कारणैर्बहुभिराजन् न दास्ये शबलान् तव वसिष्ठेनैव मुक्तस्तु विश्वामित्रो ब्रवीत्तदा संरब्धतरमत्यर्थं वाक्यं वाक्यविशारदः हैरण्यकक्षग्रैवेयान् सुवर्णाङ्कुशभूषितान् ददामि कुञ्जराणान्ते सहस्राणि चतुर्दश हैरण्यानां रथानां च
Shvetashvanam Chaturyujam. Hiranya is coming. All that means gold, huh? Hiranya. ददामि ते शतान्यष्टौ किङ्किणीकविभूषितान् हयानां देशजातानां कुलजानां महौजसां सहस्रमेकं दश च ददामि तव सुव्रत नानावर्णविभक्तानां वयस्थानां तथैव च ददाम्येकां कोटिं शबला दीयतां मम. Next five we'll do together. यावदिच्छसि रत्नानि यावदिच्छसि रत्नानि हिरण्यं वा द्विजोत्तम हिरण्यं वा द्विजोत्तम तावद्ददामि ते सर्वम् तावद्ददामि ते सर्वं दीयतां शबला मम. दीयतां शबला मम. एवमुक्तस्तु भगवान् एवमुक्तस्तु भगवान् विश्वामित्रेण धीमता विश्वामित्रेण धीमता न दास्यामीति शबलाम् न दास्यामीति शबलाम् प्राह राजन् कथञ्चन. प्राह राजन् कथञ्चन. एतदेव हि मे रत्नम् एतदेव हि मे रत्नम् एतदेव हि मे धनम् एतदेव हि मे धनम् एतदेव हि सर्वस्वम् एतदेव हि सर्वस्वम् एतदेव हि जीवितम्. एतदेव हि जीवितम्. दर्शश्च पौर्णमासश्च दर्शश्च पौर्णमासश्च यज्ञाश्चैवाप्तदक्षिणाः यज्ञाश्चैवाप्तदक्षिणाः एतदेव हि मे राजन् एतदेव हि मे राजन् विविधाश्च क्रियास्तथा विविधाश्च क्रियास्तथा अतो मूलः क्रियाः सर्वाः अतो मूलः क्रिया सर्वाः मम राजन्न संशयः. मम राजन्न संशयः. बहुना किं प्रलापेन बहुना किं प्रलापेन न दास्ये कामदोहिनीम्. न दास्ये कामदोहिनीम्. ॐ तत्सत् ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये वाल्मीकीये आदिकाव्ये बालकाण्डे 53 सर्गः. हरि ओम् तत्सत्. बालकाण्डे 53 सर्गः. हरि ओम् तत्सत्. यावदिच्छसि रत्नानि हिरण्यं वा द्विजोत्तम तावद्ददामि ते सर्वं दीयतां शबला मम. एवमुक्तस्तु भगवान् विश्वामित्रेण धीमता न दास्यामीति शबलाम् प्राह राजन् कथञ्चन. एतदेव हि मे रत्नम् एतदेव हि मे धनम् एतदेव हि सर्वस्वम् एतदेव हि जीवितम्. दर्शश्च पौर्णमासश्च यज्ञाश्चैवाप्तदक्षिणाः एतदेव हि मे राजन् विविधाश्च क्रियास्तथा. अतो मूलः क्रियाः सर्वाः मम राजन्न संशयः. बहुना किं प्रलापेन न दास्ये कामदोहिनीम्. ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 53 सर्गः. हरि ओम् तत्सत्. Thank you, Sachin ji.
Okay, so now let us next. Did we do all that? Yeah. Nay, I shall give you without reservation as many jewels and as much gold as you want. O jewel among the twice born, let Shabala be given to me. Even though solicited thus by the talented Vishwamitra, the almighty Vasishtha made the same answer. I shall on no account part with Shabala, O king. She is indeed the only jewel in my possession. Nay, she is my only wealth. She alone is really my everything. She alone is my very life. She alone is my half monthly sacrifice performed on the new moon, as well as its counterpart, that is, that performed on the full moon. Nay, all sacrificial performances concluded with abundant gifts, and even so, ritual acts of various kinds, O king. All my religious rites, no doubt, are rooted in her. O king, what is to be gained by prattling a good deal? The long and the short of it is that I shall not part with Shabala, who yields all my desired objects. Thus ends Canto 53 in the Balakanda of glorious Ramayana of Valmiki, the work of a Rishi and the oldest epic. यावदिच्छसि रत्नानि हिरण्यं वा द्विजोत्तम तावद्ददामि ते सर्वं दीयतां शबला मम एवमुक्तस्तु भगवान् विश्वामित्रेण धीमता न दास्यामीति शबलां प्राह राजन् कथञ्चन एतदेव हि मे रत्नम् एतदेव हि मे धनम् एतदेव हि सर्वस्वम् एतदेव हि जीवितम् ददर्शश्च दर्शश्च पौर्णमासश्च यज्ञाश्चैवाप्तदक्षिणाः एतदेव हि मे राजन् विविधाश्च क्रियास्तथा अतो मूलः क्रियाः सर्वाः मम राजं न संशयः बहुना किं प्रलापेन न दास्ये कामदोहिनीम् ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे त्रिपञ्चाशः सर्गः हरि ओम् तत्सत् श्रीसीतारामचन्द्रार्पणमस्तु. With His immense Kripa, we have completed this chapter beautifully. We are entering into the 54th Sarga. Nikhilatsu, please join. So in this, on Vishwamitra attempting to take away by force, Shabala seeks to know Vasishtha's mind, and at his instance produces a multitude of warriors that disperse Vishwamitra's army. Now this is the story. So now Vishwamitra has been denied. Now he is going to take it by force, and how the cow, Shabala, attacks him. Kamadhenum Vasishthopi कामधेनु वसिष्ठोऽपि यदा न त्यजते मुनिः यदा न त्यजते मुनिः दास्य शबलां राम ददास्य शबलां राम विश्वामित्रोऽन्वकर्षत विश्वामित्रोऽन्वकर्षत कामधेनु वसिष्ठोऽपि यदा न त्यजते मुनिः तदास्य शबलां राम विश्वामित्रोऽन्वकर्षत. When sage Vasishtha did not consent to part with his wish-yielding cow, that is Kamadhenu, O Rama, Vishwamitra too thereupon proceeded to take Shabala away by force to his capital. These are all exalted souls, huh? Vishwamitra and all. But see, means what are they? They are trying to show us, right? We think we are always nice, huh? And we don't see our flaws. But when a situation comes, we also become like this. By take somebody's things by force. We don't know when our mind will change. No need. Vishwamitra is very exalted soul. Okay, it's not like us ordinary. If the exalted soul is doing this, how much we are doing on day-to-day basis, it is to show us that it is showing mirror to our own nature. It is not pointing out how he is weak or this. These are all learned beings. Rishis, Maharshis, Rajarshis, kings.
नीयमानात् did I read? No. कामधेनुं वसिष्ठोऽपि यदा न त्यजते मुनिः तदास्य शबलं राम विश्वामित्रोऽन्वकर्षत नीयमाना तु शबला नीयमाना तु शबला रामराज्ञा महात्मना रामराज्ञा महात्मना दुःखिता चिन्तयामास दुःखिता चिन्तयामास रुदन्ती शोककर्षिता रुदन्ती शोककर्षिता परित्यक्ता वसिष्ठेन परित्यक्ता वसिष्ठेन किमहं सुमहात्मना किमहं सुमहात्मना याहं राजभृतैर्दीना नो याहौ विसर्गा राज याहौ राजभृतैर्दीना धियेयभृशदुःखिता प्रियेय भृशदुःखिता नीयमाना तु शबला रामराज्ञा महात्मना दुःखिता चिन्तयामास रुदन्ती शोककर्षिता परित्यक्ता वसिष्ठेन किमहं सुमहात्मना याहौ राजभृतैर्दीना प्रियेय भृशदुःखिता being हियेय taken, भृशदुःखिता correct, being taken away by force by the mighty king. Shabala, for her part, fell afflicted and distracted with grief, fell a weeping. She reflected, have I been deserted by the exceptionally high-souled Vasishtha? In that, am I being taken away in this wretched condition by the king's retainers? Sore distressed as I am. नीयमाना तु शबला रामराज्ञा महात्मना दुःखिता चिन्तयामास रुदन्ती शोककर्षिता परित्यक्ता वसिष्ठेन किमहं सुमहात्मना याहं राजभृतैर्दीना ह्रियेय भृशदुःखिता. We can do next three. किं मयापकृतं तस्य किं मयापकृतं तस्य महर्षेर्भावितात्मनः महर्षेर्भावितात्मनः यन्मामनागसन्दृष्ट्वा यन्मामनागसन् दृष्ट्वा भक्तान् त्यजति धार्मिकः भक्तान् त्यजति धार्मिकः इति सञ्चिन्तयित्वा तु इति सञ्चिन्तयित्वा तु निःश्वस्य च पुनः पुनः विश्वस्य च पुनः पुनः जगाम वेगेन तदा जगामवेगेन तदा वसिष्ठं परमौजसं वसिष्ठं परमौजसम् निर्धूयतां सदा भृत्यान् निर्धूयतांस्तदा भृत्यान् शतशः शत्रुसूदन शतशः शत्रुसूदन जगामानिलवेगेन जगामानिलवेगेन पादमूलं महात्मनः पादमूलं महात्मनः किं मयापकृतं तस्य महर्षेर्भावितात्मनः यन्मम यन्मामनागसन् दृष्ट्वा भक्तान् त्यजति धार्मिकः इति सञ्चिन्तयित्वा तु निःश्वस्य च पुनः पुनः जगाम वेगेन तदा वसिष्ठं परमौजसं निर्धूयतांस्तदा भृत्यान् शतशः शत्रुसूदन जगामानिलवेगेन पादमूलं महात्मनः. What wrong has been done by me to that eminent seer of purified mind that, even though perceiving me to be innocent and devoted to him, the pious soul should abandon me? Deeply pondering thus and sighing again and again, she for her part forthwith ran to the supremely powerful Vasishtha. Shaking off the aforesaid retainers numbering many hundred, O destroyer of foes, she at once ran swift as the wind to the soles of feet that exalted soul.
किं मयापकृतं तस्य महर्षेर्भावितात्मनः यन्मामनागसं दृष्ट्वा भक्तान् त्यजति धार्मिकः इति सञ्चिन्तयित्वा तु निःश्वस्य च पुनः पुनः जगाम वेगेन तदा वसिष्ठं परमौजसं निर्धूयतां सदा भृत्यान् शतशः शत्रुसूदन जगामानिलवेगेन पादमूलं महात्मनः शबलासारुदन्ती च शबला सारुदन्ती च क्रोशन्ती चेदमब्रवीत् रोषन्ती चेदमब्रवीत्। वसिष्ठस्याग्रतस्थित्वा वसिष्ठस्याग्रतस्थित्वा रुदन्ती मेघनिस्वना रुदन्ती मेघनिस्वना। भगवन् किं परित्यक्ता भगवन् किं परित्यक्त्वा त्वत्त्वानु त्यक्ता परित्यक्त्वा त्वत्त्वा परित्यक्ता त्यक्त्वा भगवन् किं परित्यक्ता त्वयाहं ब्रह्मणः सुत त्वयाहं ब्रह्मणः सुत। यस्माद् राजभटा मांहि यस्माद् राजभटामौहि नयन्ते त्वत्सकाशतः नयन्ते त्वत्सकाशतः। एवमुक्तस्तु ब्रह्मर्षिः एवमुक्तस्तु ब्रह्मर्षिः इदं वचनमब्रवीत् इदं वचनमब्रवीत्। शोकसन्तप्तहृदयाम् शोकसन्तप्तहृदयाम् स्वसारमिव दुःखिता स्वसारमिव दुःखिताम् शबल शबलासा रुदन्ती च क्रोशन्ती चेदमब्रवीत्। वसिष्ठस्याग्रतस्थित्वा रुदन्ती मेघनिस्वनाः रुदन्ती रुदन्ती मेघनिस्वना। भगवान् किं परित्यक्ता त्वयाहं ब्रह्मणः सुता यस्माद् राजभटामौहि नयन्ते त्वत्सकाशतः। एवमुक्तस्तु ब्रह्मर्षिः इदं वचनमब्रवीत् शोकसन्तप्तहृदयाम् स्वसारमिव दुःखिताम्। Standing before Vasishtha while shedding tears, the celebrated Shabala submitted to him as follows in a voice sonorous as the numbling of a cloud, weeping and wailing all the time. Have I been forsaken by you, O Almighty Son of Brahma? In that king's servants are actually taking me away from your presence? Questioned thus by cow, Vasishtha the Brahmana seer for his part replied as follows to Shabala, whose heart was tormented with grief as to an afflicted sister. Shabala sarudanti cha kroshanti chedamabravit vasishthasyagratasthitva hridamti meghanisvana bhagavan kim parityakta त्वयाहं ब्रह्मणः सुत यस्याद् यस्माद्राजभटा मांहि वयन्ते त्वत्सकाशतः एवमुक्तस्तु ब्रह्मर्षिः इदं वचनमब्रवीत् शोकसन्तप्तहृदयाम् स्वसारमिव दुःखिताम्. Last three for you. न त्वां त्यजामि शबले न त्वां त्यजामि शबले नापि मेऽपकृतं त्वया नापि मेऽपकृतं त्वया। एष त्वान्नयते राजा एष त्वान्नयते राजा बलान्मत्तो महाबलः बलान्मत्तो महाबलः। न हि तुल्यं बलं मह्यं न हि तुल्यं बलं मह्यं राजा त्वद्य विशेषतः राजा त्वद्य विशेषतः। बली राजा क्षत्रियश्च बली राजा क्षत्रियश्च पृथिव्याः पतिरेव च पृथिव्याः पतिरेव च यमक्षौहिणी पूर्णा यमक्षौहिणी पूर्णा गजवाजिरथाकुला गजवाजिरथाकुला
हस्तिध्वजसमाकीर्णा हस्तिध्वजसमाकीर्णा तेनासौ बलवत्तरः तेनासौ बलवत्तरः न त्वां त्यजामि शबले नापि मेऽपकृतं त्वया एष त्वान्नयते राजा बलान्मत्तो महाबलः न हि तुल्यं बलं मह्यं राजा त्वद्य विशेषतः बली राजा क्षत्रियश्च पृथिव्याः पतिरेव च इयमक्षौहिणी पूर्णा गजवाजिरथाकुला हस्तिध्वजसमाकीर्णा तेनासौ बलवत्तरः Thank you, Nikhilji. I'm not abandoning you, O Shabala, nor have you wronged me. Intoxicated with power, this very mighty king is taking you away. My strength is not equal to his. Nay, being my honored guest, the king is particularly strong today. The king Vishwamitra is a Kshatriya and the ruler of the earth to boot. Here is his army, full one Akshauhini strong, equipped with elephants, horses, and chariots, and crowded with the best of elephants. In that respect, he is mightier than us. One Akshavini is, quickly, anyone? 21,670. What? Horses. Ah, equal 21 amount of? soldiers. No, no, Soldiers. no, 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 no. 21,670 equal amount of what? One is horses, other is rathas. Then Gajas, 65,610. Then foot soldiers, 1,09,000. How much? Huh? 30. 350. Ah, 350. Everything forgot it. So that we should not forget. Huh? We have written it somewhere and we have revised it. So again, please remember. Okay. न त्वां त्यजामि शबले नापि मेऽपकृतं त्वया एष त्वान्नयते राजा बलान्मत्तो महाबलः न हि तुल्यं बलं मह्यं राजा त्वद्य विशेषतः बली राजा क्षत्रियश्च पृथिव्याः पतिरेव च इयमक्षौहिणी पूर्णा गजवाजिरथाकुला हस्तिध्वजसमाकीर्णा तेनासौ बलवत्तरः पद्माजी. So the time is up. We are going to complete the chapter. Just see in 10 minutes where we are landing, then we'll put message accordingly in the daily Gita. Eva mukta vasishthena. What happened, Padmaji? We are doing somewhere. Okay. एवमुक्ता वसिष्ठेन प्रत्युवाच विनीतवत् प्रत्युवाच विनीतवत् वचनं वचनज्ञासा वचनं वचनज्ञासा ब्रह्मर्षिमतुलप्रभम् ब्रह्मर्षिमतुलप्रभम् न बलं क्षत्रियस्याहुः न बलं क्षत्रियस्याहुः ब्राह्मणा बलवत्तराः ब्राह्मणा बलवत्तराः ब्रह्मन् ब्रह्म बलं दिव्यम् ब्रह्मन् ब्रह्म बलं दिव्यम् शास्त्राच्च बलवत्तरम् क्षात्रा च बलवत्तरम् अप्रमेयं बलं तुभ्यम् अप्रमेयं बलं तुभ्यम् न त्वया बलवत्तरः न त्वया बलवत्तरः विश्वामित्रो महावीर्यः विश्वामित्रो महावीर्यः तेजस्तव दुरासदम् तेजस्तव दुरासदम् हम्म, एवमुक्ता वसिष्ठेन प्रत्युवाच विनीतवत् वचनं वचनज्ञ
वचनौ वचनज्ञासा ब्रह्मर्षि मतुलप्रभम् न बलं क्षत्रियस्य बहुः न बलं क्षत्रियास् न बलं Just relax. न बलं क्षत्रिया Don't stress yourself. Just breathe little. Take few deep breaths. Don't stress. Just chant coolly. You chant very well, I know. No need to stress. Just take few deep breaths. न बलं क्षत्रियस्याहुः ब्राह्मणा बलवत्तराः ब्रह्मन् ब्रह्म बलं दिव्यम् क्षात्रा च बलवत्तरम् अप्रमेयं बलं तुभ्यं न त्वया बलवत्तरः विश्वामित्रो महावीर्यः तेजस्तव दुरासदम् Excellent. Just stay cool. Thus, addressed by Vasishtha, Shabala, who correctly understood the sense of others' speech, replied as follows, like a meek lady to Brahmana, seer of matchless splendor. The wise declare the strength of a Kshatriya as a naught as compared to that of a Brahmana. Brahmanas are decidedly stronger than the Kshatriyas. The strength of a Brahmana, O Holy One, is spiritual, and such is superior to that of a Kshatriya. Your strength is immeasurable, though very powerful. Vishwamitra is not stronger in comparison with you. Your glory is unassailable. Who is saying? Sabala to Vasishtha. एवमुक्ता वसिष्ठेन प्रत्युवाच विनीतवत् वचनं वचनज्ञासा ब्रह्मर्षिमतुलप्रभम् न बलं क्षत्रियस्याहुः ब्राह्मणा बलवत्तराः ब्रह्मन् ब्रह्म बलं दिव्यम् क्षात्रा च बलवत्तरम् प्रमेयं बलं तुभ्यं न त्वया बलवत्तरः विश्वामित्रो महावीर्यः तेजस्तव दुरासदम्. Next three. नियुङ्क्ष्व मां महातेजः नियुङ्क्ष मां महातेजः त्वं ब्रह्म बलसंहृताम् त्वं ब्रह्म बलसंभृताम् तस्य दर्पं बलं यत्नम् तस्य दर्पं बलं यत्नम् नाशयामि दुरात्मनः नाशयामि दुरात्मनः इत्युक्तस्तु तया राम इत्युक्तस्तु तया राम वसिष्ठस्तु महायशाः वसिष्ठस्तु महायशाः सृजस्वेति तदोवाच सृजस्वेति तदुवाच परबलार्दनम् बलं परबलार्दनम् These 200. अप्रमेयं बलं तुभ्यं न Niyungshva. त्वया So we did that. Niyungshva. नियुङ्क्ष्व मां महातेजः त्वं ब्रह्म बलसंभृताम् तस्य दर्पं बलं यत्नं नाशयामि दुरात्मनः इत्युक्तस्तु तया राम वसिष्ठस्तु महायशाः सृजस्वेति तदुवाच बलं परबलार्दनम् Command you me, who fostered as I am by your Brahmanical spiritual strength, O exceptionally glorious sage, shall put an end to the pride, strength, and endeavor of that wretch of a Vishwamitra. Urged as aforesaid by her, O Rama, the illustrious Vasishtha for his part forthwith say, create a force capable of destroying the enemy's army. Here it clears. नियुङ्क्ष्व मां महातेजः त्वं ब्रह्मबलसंहृता तस्य दर्पं बलं यत्नं नाशयामि दुरात्मनः इत्युक्तस्तु तया राम वसिष्ठस्तु महायशाः सृजस्वेति तदोवाच बलं परबलार्दनम् till 22 let's go तस्य तद्वचनं श्रुत्वा तस्य तद्वचनं श्रुत्वा सुरभिः सा सृजत्तदा सुरभिः सा सृजत्तदा स्याहुं भारवोत्सृष्टाः
तस्याहुम्भारवोत्सृष्टाः सो पहल्वा शतशो नृप पहल्वा शतशो नृप नाशयन्ति बलं सर्वम् नाशयन्ति बलं सर्वम् स्वामित्रस्य पश्यतः विश्वामित्रस्य पश्यतः राजा परमक्रुद्धः स राजा परमक्रुद्धः क्रोधविस्फारिते क्षणः क्रोधविस्फारिते क्षणः पहल्वान् नाशयामास पहल्वान् नाशयामास शस्त्रैरुच्चावचैरपि शस्त्रैरुच्चावचैरपि स्वामित्रार्दितान् दृष्ट्वा विश्वामित्रार्दितान् दृष्ट्वा पहल्वान् शतशस्तदा पहल्वान् शतशस्तदा शरदि नो भूय एवासृजद्घोरान् भूय एवासृजद्घोरान् शकान् यवनमिश्रितान् शकान् यवनमिश्रितान् तैरासीत् संवृता भूमिः तैरासीत् संवृता भूमिः शकैर्यवनमिश्रितैः शकैर्वनमिश्रितैः यवन शकैर्यवनमिश्रितैः प्रभावद्भिर्महावीर्यैः प्रभावद्भिरमहावीर्यैः हिरनो भिर् प्रभावद्भिर्महावीर्यैः प्रभाविद्भिरमहा प्रभा प्रभावद् प्रभावद्भिर्महावीर्यैः करेक्ट हेमकिञ्जल्कसन्निभैः हेमकिञ्जल्कसन्निभैः सन्निभैः तीक्ष्णासि पट्टिशधरैः तीक्ष्णासि पट्टिशैर्धि तीक्ष्णासि पट्टिशधरैः sorry we should do ti dirgha तीक्ष्णासि पट्टिशधरैः तीक्ष्णासि पट्टिशधरैः हेमवर्णाम्बरावृतैः हेमवर्णाम्बरावृतैः okay finish this much first तस्य तद्वचनं श्रुत्वा सुरभिः सासृजत्तदा तस्याहुम्भारवोत्सृष्टाः पह्लवा शतशो नृप नाश्यन्ति बलं सर्वं विश्वामित्रस्य पश्यतः स राजा परमक्रुद्धः क्रोधविस्फारिते क्षणः पह्लवान् नाशयामास शस्त्रैरुच्चावचैरपि विश्वामित्रादितान् दृष्ट्वा पह्लवान् शतशस्तदा भूय एवासृजद्घोरान् शकान् यवनमिश्रितान् तैरासीत् संवृता भूमिः शकैर्यवनमिश्रितैः प्रभावद्भिर्महावीर्यैः हेमकिञ्जल्कसन्निभैः तीक्ष्णासि पट्टिशैर्धरैः पट्टिशैर्नो पट्टिश तीक्ष्णासि पट्टिशधरैः हेमवर्णाम्बरावृतैः completed निर्दग्धं तद्बलं सर्वम् निर्दग्धन् तद्बलं सर्वम् प्रदीप्तैरिव पावकैः प्रदीप्तैरिव पावकैः ततोस्त्राणि महातेजाः ततोस्तानि महातेजाः विश्वामित्रो मुमोचः विश्वामित्रो मुमोचः ते यवनकाम्बोजाः
तस्ते यवनकाम्बोजाः बर्बराश्चाकुलीकृताः बर्बराश्चाकुलीकृताः। ॐ तत्सत् ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे इत्यार्षे श्रीमद् रामायणे वाल्मीकिहे आदिकाव्ये वाल्मीकिये आदिकाव्ये बालकाण्डे चतुःपञ्चाशः सर्गः हरि ओम् तत्सत् बालकाण्डे चतुःपञ्चाशः सर्गः। ॐ तत्सत्। निर्दग्धम् निर्दग्धं तद्बलं सर्वं प्रदीप्तैरिव पावकैः ततोऽस्त्राणि महातेजाः ततोऽस्त्राणि ततोऽस्त्राणि महातेजाः विश्वामित्रो मुमोचः तैस्ते यवनकाम्बोजाः बर्बराश्चाकुलीकृताः। ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये बालकाण्डे चतुष्पञ्चाशः सर्गः। ॐ तत्सत् हरि ओम्। चतुःपञ्चाशत्, not chatu. Two is short. Good. Thank you, चतुः Padmaji. चतुः Yeah, thank you. No need to message in daily Gita. I'll try to do it fast and finish up in 5 minutes. Hearing the aforesaid command of sage Vasishtha, the said wish-yielding cow forthwith produced a number of warriors created by her very bellow. O king, Pahallavas in their hundreds began to destroy the whole army under the very eye of Vishwamitra. Highly enraged and with his eyes dilated through anger, King Vishwamitra too made short work of the Pahallavas by means of his weapons of various kinds. Seeing the Pahallavas killed in their hundreds by Vishwamitra, Shabala immediately produced next the terrible Shakas who were akin to Yavanas. The land was flooded with these brilliant and most powerful Shakas that were akin to the Yavanas, resembled the filaments of the champaka flower in color, carried sharp-edged swords and patishas, a kind of spear, on their person, and were clad in yellow. The entire army of Vishwamitra was consumed by them as by blazing fires. Thereupon it is said, the highly glorious Vishwamitra discharged a number of missiles. By them, those Yavanas and Kambojas, another species of Mlechas, as well as the Barbaras, still another species of Mechlas, were thrown into confusion. Thus ends Canto 54 in Balakand of the glorious Ramayana of Valmiki, the work of Rishi and the oldest epic. तस्य तद्वचनं श्रुत्वा सुरभिः सा सृजत् तदा तस्याहुं भारवोत्सृष्टाः पह्लवा, that should be the pronunciation. I think we did pahalva something. Pahlava. So her is half and la should come full. Pahlava shatasho nrupa नाशयन्ति बलं सर्वं विश्वामित्रस्य पश्यतः स राजा परमक्रुद्धः क्रोधविस्फारिते क्षणः पहलवान् नाशयामास शस्त्रैरुच्चावचैरपि विश्वामित्रार्दितान् दृष्ट्वा पहलवान् शतशस्तदा भूय एवासृजद्घोरान् शकान् यवनमिश्रितान् तैरासीत् संवृता भूमिः शकैर्यवनमिश्रितैः प्रभावद्भिर्महावीर्यैः हेमकिञ्जल्कसन्निभैः तीक्ष्णासि पट्टिशधरैः हेमवर्णाम्बरावृतैः निर्दग्धं तद्बलं सर्वं प्रदीप्तैरिव पावकैः ततोऽस्त्राणि महातेजाः विश्वामित्रो मुमोचः तैस्ते यवनकाम्बोजाः बर्बराश्चाकुलीकृताः ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकिः आदिकाव्ये बालकाण्डे चतुःपञ्चाशः सर्गः हरि ओम् तत्सत् श्री सीतारामचन्द्रार्पणमस्तु ॐ
ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः हरिः ओम् श्रीगुरुभ्यो नमः हरिः ओम् श्री सीतारामचन्द्रार्पणमस्तु ॐ. So with his immense krupa, we have completed 2 sargas, but we'll wait for the next week to see how he is getting destroyed and what he reacts and what happens to Vishwa. Hari Om everyone. Thank you for joining. Sorry for rushing towards the end, but we'll do the it on time. Thank you. Hari Om Ji. Hari Om. Thank you, Varsha ji. Thank you, Ji. Thank you. Hari Om Thank Ji. you. Hari Om. Hari Om.